पृथ्वी शांतिरापः शांतिरोगदयः शांतिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति जयत्पुजित्वानि धूपं दीपं दर्शयामि भक्त्या दीपं प्रयच्छामि देवायो परमात्मने त्राहि मां निर्यात् घोरा दीपज्योतिर्नमोस्तुते धूपं दीपं दर्शयामि हस्तप्रक्षालनम् पृथ्वी शांतिरापः शांतिरोगदयः शांतिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति जयत्पुजित्वानि धूपं दीपं दर्शयामि भक्त्या दीपं प्रयच्छामि देवायो परमात्मने त्राहि मां निर्यात् घोरा दीपज्योतिर्नमोस्तुते धूपं दीपं दर्शयामि हस्तप्रक्षालनम् पृथ्वी शांतिरापः शांतिरोगदयः शांतिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति जयत्पुजित्वानि धूपं दीपं दर्शयामि भक्त्या दीपं प्रयच्छामि देवायो परमात्मने त्राहि मां निर्यात् घोरा दीपज्योतिर्नमोस्तुते धूपं दीपं दर्शयामि हस्तप्रक्षालनम्